नमः। ॐ जालगम्य निरञ्जनाय नमः। ॐ सहस्रमूर्ध्वे नमः। ॐ देवेन्द्राय नमः। ॐ सर्वशस्त्रप्रभञ्जनाय नमः। ॐ मुण्डाय नमः। ॐ विरूपाय नमः। ॐ विकृतये नमः। ॐ दण्डिने नमः। ॐ दान्ताय गुणोत्तराय नमः। ॐ धनाध्यक्षाय नमः। ॐ पिङ्गलाक्षाय नमः। ॐ नीलग्रीवाय नमः। ॐ निरामयाय नमः। ॐ सहस्रबाहवे नमः। ॐ सर्वेशाय नमः। ॐ शरण्याय नमः। ॐ सर्वलोकहृदे नमः। ॐ पद्मासनाय नमः। ॐ परञ्ज्योतिषे नमः। ॐ परावरपराय नमः। ॐ फलाय नमः। ॐ पद्मगर्भाय नमः। ॐ महागर्भाय नमः। ॐ विश्वगर्भाय नमः। ॐ विचक्षणाय नमः। ॐ परावरज्ञाय नमः। ॐ वरदाय नमः। ॐ वरेशाय नमः। ॐ महायशसे नमः। ॐ देवासुरगुरवे देवाय नमः। ॐ देवासुरनमस्कृताय नमः। ॐ देवासुरमहामन्त्राय नमः। ॐ देवासुरमहाश्रयाय नमः। ॐ देवाधिदेवाय नमः। ॐ देवर्षये नमः। ॐ श्रेष्ठाय नमः। ॐ सर्वदेवोत्तमोत्तमाय नमः। ॐ शिवध्यानरताय नमः। ॐ श्रीमते नमः। ॐ शिखण्डिने नमः। ॐ पार्वतीप्रियाय नमः। ॐ वज्रहस्ताय नमः। ॐ सुविष्टम्भिने नमः। ॐ नृसिंहनिपातनाय नमः। ॐ ब्रह्मचारिणे नमः। ॐ लोकचारिणे नमः। ॐ धर्मचारिणे नमः। ॐ धनाधिपाय नमः। ॐ नन्दिने नमः। ॐ नन्दीश्वराय नमः। ॐ नग्नाय नमः। ॐ अनग्नव्रतधराय नमः। ॐ शुचये नमः। ॐ लिङ्गाध्यक्षाय नमः। ॐ सुराध्यक्षाय नमः। ॐ युगाध्यक्षाय नमः। ॐ युगन्धराय नमः। ॐ स्ववशाय नमः। ॐ स्वर्गताय नमः। ॐ स्वर्गाय नमः। ॐ स्वराय नमः। ॐ स्वरमयाय नमः। ॐ स्वनाय नमः। ॐ बीजाध्यक्षाय नमः। ॐ जीवकर्त्रे नमः। ॐ धर्मकर्त्रे नमः। ॐ धर्मवर्धनाय नमः। ॐ दम्भाय नमः। ॐ अदम्भाय नमः। ॐ महादम्भाय नमः। ॐ सर्वभूतमहेश्वराय नमः। ॐ श्मशाननिलयाय नमः। ॐ शिष्याय नमः। ॐ सेतवे नमः। ॐ अप्रतिमाकृतये नमः। ॐ लोकान्तरस्फुटाय लोकाय नमः। ॐ त्र्यम्बकाय नमः। ॐ भक्तवत्सलाय नमः। ॐ अन्धकारये नमः। ॐ मखद्वेषिणे नमः। ॐ विष्णुकन्धरपातनाय नमः। ॐ वीतदोषाय अक्षय्यगुणाय नमः। ॐ दक्षारगे नमः। ॐ भूषदन्तहृदे नमः। ॐ धूर्जटगे नमः। ॐ खण्डपरशवे नमः। ॐ सकलाय नमः। ॐ निष्कलाय नमः। ॐ घनाय आकाराय नमः। ॐ सकलाधाराय नमः। ॐ पाण्डुरङ्गाय नमः। ॐ मृडाय नमः। ॐ नटाय नमः। ॐ पूर्णाय पूरयित्रे नमः। ॐ पुण्याय नमः। ॐ सुकुमाराय नमः। ॐ सुलोचनाय नमः। ॐ सावगानप्रियाय नमः। ॐ क्रूराय नमः। ॐ पुण्यकीर्तये नमः। ॐ अनामयाय नमः। ॐ मनोजवाय नमः। ॐ तीर्थकराय नमः। ॐ जटिलाय नमः। ॐ जीवितेश्वराय नमः। ॐ जीवितान्तकराय नमः। ॐ अनन्ताय नमः। ॐ वसुरेतसे नमः। ॐ वसुप्रदाय नमः। ॐ सद्गतये नमः। ॐ सत्कृतये नमः। ॐ शान्ताय नमः। ॐ कालकण्ठाय नमः। ॐ कलाधराय नमः। ॐ मानिने नमः। ॐ मनवे नमः। ॐ महाकालाय नमः। ॐ सद्भूतये नमः। ॐ तत्परायणाय नमः। ॐ चन्द्रसञ्जीवनाय नमः। ॐ कास्त्रे नमः। ॐ लोकगूढाय नमः। ॐ अमराधिपाय नमः। ॐ लोकबन्धवे नमः। ॐ लोकनाथाय नमः। ॐ कृतज्ञाय नमः। ॐ कीर्तिभूषणाय नमः। ॐ अनपायाय नमः। ॐ अक्षय्याय नमः। ॐ शान्ताय नमः। ॐ सर्वशस्त्रभृताङ्गराय नमः। ॐ तेजोमयाय नमः। ॐ द्युतिधराय नमः। ॐ लोकनाथाय नमः। ॐ अग्रण्यै नमः। ॐ अह्ने नमः। ॐ शुचिस्मिताय नमः। ॐ प्रसन्नात्मने नमः। ॐ दुर्जयाय नमः। ॐ दुरतिक्रमाय नमः। ॐ ज्योतिर्मयाय नमः। ॐ जगन्नाथाय नमः। ॐ निराकाराय नमः। ॐ जलेश्वराय नमः। ॐ तुम्ब्रवीराय नमः। ॐ महाशोकाय नमः। ॐ अशोकाय शोकनाशनाय नमः। ॐ त्रिलोकेशाय नमः। ॐ त्रिलोकात्मने नमः। ॐ शुद्धाय नमः। ॐ बुद्धये नमः। ॐ अधोक्षजाय नमः। ॐ अव्यक्तलक्षणाय नमः। ॐ व्यक्ताय नमः। ॐ व्यक्ताव्यक्ताय नमः। ॐ विशाम्पतये नमः। ॐ वरशीलाय वरगुणाय नमः। ॐ नभसे नमः। ॐ गव्याय नमः। ॐ मयाय नमः। ॐ ब्रह्मविष्णुप्रजापालाय नमः। ॐ हंसाय नमः। ॐ हंसगतये नमः। ॐ मतये नमः। ॐ वेधसे नमः। ॐ विधात्रे नमः। ॐ धात्रे नमः। ॐ स्रष्ट्रे नमः। ॐ हर्त्रे नमः। ॐ चतुर्मुखाय नमः। ॐ कैलासशिखरवासिने नमः। ॐ सर्वावासाय तथागतये नमः। ॐ हिरण्यगर्भाय नमः। ॐ गगनाय नमः। ॐ पुरुषाय नमः। ॐ पूर्वजाय पित्रे नमः। ॐ भूतालयाय नमः। ॐ भूतपतये नमः। ॐ भूतिदाय नमः। ॐ भुवनेश्वराय नमः। ॐ संयोगिने नमः। ॐ योगवित्सृष्टे नमः। ॐ ब्राह्मणाय नमः। ॐ ब्राह्मणप्रियाय नमः। ॐ वेदप्रियाय देवनाथाय नमः। ॐ दैवज्ञाय नमः। ॐ दैवचिन्तकाय नमः। ॐ विषवाक्षाय नमः। ॐ विलोमाक्षाय नमः। ॐ विषादाय नमः। ॐ विषमर्दनाय नमः। ॐ निर्ममाय नमः। ॐ निरहङ्काराय नमः। ॐ निर्मोहाय निरुपद्रवाय नमः। ॐ दर्पघ्ने नमः। ॐ दर्पदाय नमः। ॐ दृप्ताय नमः। ॐ सर्वत्वपरिवर्तकाय नमः। ॐ सप्तजिह्वाय नमः। ॐ सहस्रार्चिषे नमः। ॐ स्निग्धप्रकृतिदक्षिणाय नमः। ॐ भूतभव्यभवन्नाथाय नमः। ॐ प्रभवाय नमः। ॐ भ्रान्तिनाशनाय नमः। ॐ अर्थाय नमः। ॐ अनर्थाय नमः। वरदाय नमः। ॐ विविक्ताय नमः। ॐ श्रुतिसागराय नमः। ॐ अनिर्विण्णाय नमः। ॐ गुणग्राहिणे नमः। ॐ निष्कलङ्काय नमः। ॐ कलङ्कघ्ने नमः। ॐ स्वभावभद्राय नमः। ॐ मध्यस्थाय नमः। ॐ शत्रुघ्नाय नमः। ॐ शत्रुतापनाय नमः। ॐ शिखण्डिने नमः। ॐ कवचिमृत्यवे नमः। ॐ सर्वजित्सिंहाय नमः। ॐ तेजोराशये नमः। ॐ महामणये नमः। ॐ असङ्ख्येयाय नमः। ॐ अप्रमेयात्मने नमः। ॐ वीर्यवते नमः। ॐ कार्यकोविदाय नमः। ॐ वेद्याय वैद्याय नमः। ॐ विजद्गोत्रे नमः। ॐ सप्तावरमुनीश्वराय नमः। ॐ अनुत्तमाय नमः। ॐ दुराधर्षाय नमः। ॐ मधुरप्रियदर्शनाय नमः। ॐ सुरेशाय नमः। ॐ शरणाय नमः। ॐ शर्मणे नमः। ॐ सर्वदेवाय नमः। ॐ सताङ्गतये नमः। ॐ कालभक्षाय नमः। ॐ अलङ्कारये नमः। ॐ किङ्किणीकृतवासुकये नमः। ॐ महेश्वासाय नमः। ॐ महीभर्त्रे नमः। ॐ निष्कलङ्काय नमः। ॐ विशृङ्खलाय नमः। ॐ द्युमणये नमः। ॐ तरणये नमः। ॐ धन्याय नमः। ॐ सिद्धिदाय नमः। ॐ सिद्धिसाधनाय नमः। ॐ विवृताय नमः। ॐ संवृताय नमः। ॐ व्यूढोरस्काय नमः। ॐ महाभुजाय नमः। ॐ एकज्योतिषे नमः। ॐ निरातङ्काय नमः। ॐ नरनारायणप्रियाय नमः। ॐ निर्लोभाय नमः। ॐ निष्प्रपञ्चात्मने नमः। ॐ निर्व्यग्राय नमः। ॐ व्यग्रनाशनाय नमः। ॐ स्तव्याय नमः। ॐ स्तवप्रियाय नमः। ॐ स्तोत्रे नमः। ॐ व्याप्तमूर्तये नमः। ॐ अनाकुलाय नमः। ॐ निर्वञ्जपदोपायाय नमः। ॐ विद्याराशये नमः। ॐ अकृत्रिमाय नमः। ॐ प्रशान्तदृष्टये नमः। ॐ अक्षुद्राय क्षुद्रघ्ने नमः। ॐ नित्यसुन्दराय नमः। ॐ धुर्याय नमः। ॐ अग्रधुर्याय नमः। ॐ धात्रीशाय नमः। ॐ चाकल्याय नमः। ॐ शार्वरीपतये नमः। ॐ परमार्थगुरवे नमः। ॐ व्याप्ताय नमः। ॐ शुचये नमः। ॐ आश्रितवत्सलाय नमः। ॐ रसाय नमः। ॐ रसज्ञाय नमः। ॐ सारज्ञाय नमः। ॐ सर्वसत्त्वावलम्बनाय नमः। ॐ श्री साम्ब सदाशिवाय नमः। ॐ शिवाय नमः। ॐ महेश्वराय नमः। ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कपर्दिने नमः। ॐ नीललोहिताय नमः। ॐ शङ्कराय नमः। ॐ शूलपाणये नमः। ॐ खट्वाङ्गिने नमः। ॐ विष्णुवल्लभाय नमः। ॐ शिपिविष्टाय नमः। ॐ अम्बिकानाथाय नमः। ॐ श्रीकण्ठाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भवाय नमः। ॐ शर्वाय नमः। ॐ त्रिलोकेशाय नमः। ॐ शितिकण्ठाय नमः। ॐ शिवप्रियाय नमः। ॐ उग्राय नमः। ॐ कपालिने नमः। ॐ कामारये नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटाक्षाय नमः। ॐ कालकालाय नमः। ॐ कृपानिधये नमः। ॐ भीमाय नमः। ॐ परशुहस्ताय नमः। ॐ मृगपाणये नमः। ॐ जटाधराय नमः। ॐ दैवः। ॐ दुर्धर्षाय नमः। ॐ गिरीशाय नमः। ॐ गिरिशाय नमः। ॐ अनघाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भग्गाय नमः। ॐ गिरिधन्वने नमः। ॐ गिरिप्रियाय नमः। ॐ कृत्तिवाससे नमः। ॐ पुरारातये नमः। ॐ भगवते नमः। ॐ प्रमथाधिपाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सूक्ष्मतनवे नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरवे नमः। ॐ व्योमकेशाय नमः। ॐ महासेनजनकाय नमः। ॐ चारुविक्रमाय नमः। ॐ रुद्राय नमः। ॐ भूतपतये नमः। ॐ स्थानवे नमः। ॐ महिर्बुद्ध्याय नमः। ॐ दिगम्बराय नमः। ॐ अष्टमूर्तये नमः। ॐ अनेकात्मने नमः। ॐ सात्विकाय नमः। ॐ शुद्धविग्रहाय नमः। ॐ शाश्वताय नमः। ॐ खण्डपरशवे नमः। ॐ अजाय नमः। ॐ पापविमोचनाय नमः। ॐ मृडाय नमः। ॐ पशुपतये नमः। ॐ देवाय नमः। ॐ महादेवाय नमः। ॐ अव्ययाय नमः। ॐ हरये नमः। ॐ पोषदन्तभिदे नमः। ॐ अव्यग्राय नमः। ॐ दक्षाध्वरहराय नमः। ॐ हराय नमः। ॐ भगनेत्रभिदे नमः। ॐ अव्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपादे नमः। ॐ अपवर्गप्रदाय नमः। ॐ अनन्ताय नमः। ॐ तारकाय नमः। ॐ परमेश्वराय नमः। विश्वेश्वर विभो।